श्री अच्युताष्टकम् अच्युतं केशवं रामनारायणं कृष्ण दामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभा माधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे शङ्खिने चक्रिणि रुक्मिणी रागिने जानकी जानये वल्लवी वल्लभायार्चितायात्मनि कंसविध्वंसिने वंशिने ते नमः कृष्णगोविन्द रामनारायण श्रीपते वासुदेवाजितश्रीनिधि अच्युतानन्त हि माधवाधोक्षजा द्वारका नायका द्रौपदी रक्षका राक्षसक्षोभित शोभितसीतया शोभितो दण्डकारण्यभूपुण्यताकारणः लक्ष्मणो नान्वितो वानरैः सेवितो अगस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टको निष्टकृद्वेषीनां केसिहाकं सहृद्वंशिका वादकः पूतनाकोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवस्पुस्फरद्वाससं प्रावृढं भोधवत्पोळसद्विग्रहम् वन्ययामा शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलै भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकीयोरकम् कङ्कणप्रोज्वलं किङ्किनी मञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पटीदिष्टदं प्रेमतः प्रत्यहं पुरुष सस्पृहम् वृत्ततः सुन्दरं वेद्यविश्वम्भरं तस्य वस्यो हरिर्जायति तस्य हरिर्जायति सत्वरम् अच्युतं केशवं रामनारायणं कृष्ण वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभा माधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे शङ्खिने चक्रिणि रुक्मिणी रागिने जानकी जानये वल्लवी वल्लभायार्चितायात्मनि कंसविध्वंसिनी वंशिनी ते नमा विष्णवे जिष्णवे शङ्खिने चक्रिणि रुक्मिणी रागिने जानकी जानये वल्लवी वल्लभायार्चितायात्मनि कंसविध्वंसिनी वंशिने ते नमः कृष्णगोविन्द रामनारायण श्रीपते वासुदेवाजितश्रीनिधे अच्युतानन्तैः माधवाधोक्षजा द्वारका नायका द्रौपदी रक्षका राक्षसक्षोभित सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः लक्ष्मणो नान्वितो वानरैः सेवितो अगस्त्यसम्पूजितो राघवः पातु धेनुकारिष्टको निष्टकृद्वेषिना केसिहाकं सहृद्वंशिकावादकः पूतनाकोपकः सूरजाखेल नो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवस्पुस्फरद्वाससं प्रावृढं वन्ययामालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलै भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकीयोरकम् कङ्कनप्रोज्वलं किङ्किनी मञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पटीरिष्टदं प्रेमतः प्रत्यहं पुरुष सस्पृहम् वृत्ततः सुन्दरं वेद्यविश्वम्भरं तस्य वस्यो हरिर्जायते तस्य सत्वरम्